इन्द्राग्नेनवतिं पुरदासपत्नेरधोनुतम् साकमेकेन कर्मणा शुचिन्नस्तमन्नवजातमद्येन्द्राग्निवृत्रहण सुषेधा उभाहि वागं सुहवाजो हवीमिता वाजगं सद्य उषते धेष्ठा अयमत्वा पथस्पते रथन्नवाजसतये धिये पुषन्न यज्महि पथस्पथः परिपतिं वचस्यागामेन कृत अभ्यानडर्कम् स नो रासच्छुरुधश्चन्द्रा ग्रधियं धियगं शेषधाति प्रपोषा क्षेत्रस्य पतिना वयगं हितेनेव जयामसि कामश्वं पोषयित्वा स नो मृडाति दृशे क्षेत्रस्य पते मधुमन्तमोर्मिन् धेनुरिव पयो अस्मासु धुक्ष्वा मधश्च्युतं घृतमिव सुपूतमृतस्य नः पतयो मृडयन्तु अग्नेन यसुपथराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्म जुहुरानमेन भूयिष्ठा तेन मुक्तिं विधेम आदेवानामपि पन्थामगन्मय छक्नवाम तदनु प्रवढम् अग्निर्विद्वान् स यजात्से दुहोतासो अध्वरान् सरुतोन् कल्पयाति यद्वाहिष्ठन् तदग्नये बृहदर्च विभावसो महिषेव त्वत्रये स्वद्वाज उदीरते अग्ने त्वं पारयानं यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पश्च पृथ्वे बहुलान उर्वि भवतो कायतनय यशयोः त्वमग्ने व्रतप असि देवामर्त्येष्वा त्वं यज्ञेष्वेद्यः यद्वा वयं प्रमिनाम व्रतानि विदुषान् देवा अविदुष्टरासः अग्नेष्टद्वेष्वमापृणाति विद्वान् येभिर्देवागं ऋतुभिः कल्पयाति वसन्ते नर्तुना देवाः वसवस्त्रवृतास्तुतम् रथन्तरेण तेजसा हविरिन्द्रेव यो दधुः ग्रीष्मेण देव ऋतुना रुद्राः पञ्चदशे स्तुतम् बृहतायशसा बलम् हविरिन्द्रेव यो दधुः वर्षाभिरऋतुना दित्याः
स्तोमे सप्तदशे स्तुतं वैरूपेण विशोजसा हविरेन्द्रे वयो दधुः शारदेनर्तुना देवाः एकविघं शरभवस्तुतं वैराजेन श्रिया श्रियं हविरेन्द्रे वयो दधुः हेमन्तेनर्तुना देवाः मरुतस्त्रिणवेस्तुतं बलेन शक्वरे सह हविरेन्द्रे वयो दधुः शैशिरेनर्तुना देवाः त्रयस्त्रिगं शेमृतग्रेस्तुतं सत्येन रेवतेः क्षत्रं हविरेन्द्रे वयो दधुः वक्त्राब्जे भाग्यलक्ष्मीः करतलकमले सर्वदा दानलक्ष्मीः दार्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः महितविजयतां सर्वसाम्राज्यलक्ष्मीः श्रियमेवावरुन्धे शीते वादे पुनन्निवेत्याः क्षेमो वै राष्ट्रस्य शीतो वादः क्षेममेवावरुन्धे ईशानां जगतस्य वेङ्कटपतेर्विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरं श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।
ಕಂಟಿ ಶುಕ್ರವಾರ ಮುಗಡಿಯಲೇಡಿನಂತ ಕಂಟಿ ಹಲಮೇಲ್ ಮಂಗ ಅಂಡನುಂಡೆ ಸ್ವಾಮಿನಿ ಕಂಟಿ ಶುಕ್ರವಾರ ಮುಗಡಿಯಲೇಡಿನಂತ ಕಂಟಿ ಹಲಮೇಲ್ ಮಂಗ ಅಂಡನುಂಡೆ ಸ್ವಾಮಿನಿ ಕಂಟಿ ಶುಕ್ರವಾರ ಮುಗಡಿಯಲೇಡಿನಂತ ಕಂಟಿ ಹಲಮೇಲ್ ಮಂಗ ಅಂಡನುಂಡೆ ಸ್ವಾಮಿನಿ ಕಂಟಿ ಲಂದಿ ಕಡಬೆಟ್ಟಿ ಸೊಂಬು ತೋಗೋಣ ಮುಗಟ್ಟಿ ಕಮ್ಮನಿ ಕದಂಬಾಮು ಕಪ್ಪು ಬಂದೀರು ಸೊಂಬು ಲಂದಿ ಕಡಬೆಟ್ಟಿ ಸೊಂಬು ತೋಗೋಣ ಮುಗಟ್ಟಿ ಕಮ್ಮನಿ ಕದಂಬಾಮು ಕಪ್ಪು ಬಂದೀರು ಚಮ್ಮ ಸೋನ ಬಿಟ್ಟು ಬೇಡ
వచ్చిను అల మేలు మంగ వచ్చిను అల మేలు మంగ ఈ పచ్చల నెలయాల మనది చలంగ వచ్చిను అల మేలు మంగ ఈ పచ్చల నెలయాల మనది చలంగ వచ్చిను అల Thank you.
ఉండండి ఒగడు తుమి ఏమని ఒగడు తుమి ఇకని ను కామని సోబగుల కలమేల్
जम्मू